पुरोगमै सर्वे च पूर्वैराचार्यै सर्वदायास्तु मङ्गलम्। 12:30 1 గంటల నుంచి 4 कालं चरणं सर्वव्याधिवारणं समस्तपापक्षेत्रम् आञ्जनेय स्वामी पादोदकं पावनं शुभं लक्ष्मीनाथसमारम्भाचार्यपर्यन्तां परम्परां यो नित्यमच्युतपदाम्बुजयुग्मरुक्मौ व्यामोहनसदाक्षणाय मेने अस्मद्गुरोर्भगवते दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये मातापितास्तनयादिभूति सर्वं हितेन्द्रनेमेन मदन्वयानहम् आद्यस्तनप्रभृतेरफलाभिरामं श्रीमत्सदग्रीवरं प्रणमामि मूर्धना भूतं सरच्चमताव्यवट्टनाथा श्रीभक्तिसारकृतशेखरयोगिनान् भक्तान्द्रेण वरकालिकेन्द्रमिश्रान् श्रीमत्पराङ्कुशमनं प्रणतोऽस्मि नित्यं गुरुमुखमणदित्यप्राह वेदान्नशेषान्